पूर्णमादाय पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। श्रीपरमात्मने नमः। अथ श्री विष्णु सहस्रनाम स्तोत्रम्। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। श्रीविष्णुवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात्। विष्णुवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्याश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां योऽव्ययः पिता। यथा सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शत्रुपापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि हृदये। विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूता परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। यो योगविदानेता प्रधानः पुरुषेश्वरः नारसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थाणुभूतादिनिधिरव्ययः समभवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयं शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो वरप्रभो विश्वकर्मा मनुस्पष्टा सविशास्तविरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्ष प्रतर्दनः प्रभुतः स्त्रीककुब्धाम पवित्रं मङ्गलं परम्। ईशान प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रम अनुत्तमो दानधर्षकृतज्ञकृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शन अजः सर्वेश्वर सिद्धः सिद्धि सर्वादिरच्युतः विशाखपिरमेयात्मा सर्वयोगविनिश्रितः वसुर्वसुमना सत्य समात्मा संवितः समः अमोघः पुण्डरीकाक्षो विश्वकर्मा वृषाकृतिः रुद्रो शिरावभ्रुर्विश्वयोनिः शुचिश्रवः अमृतः शाश्वतस्थाणुर्वरारोहो महातपः सर्वः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्द्रष्टः चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसु उपेन्द्रो वामनः प्रांशुरमोघः शुचिरुर्जितः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपो श्रीमान् मेयात्मा महादृदृक् महेश्वासो महीभर्ता श्रीनिवासः सततं गतिः अनिरुद्धः सुरानन्दो गोविन्द
गोविन्दो गोविदाम्बतिः मरीचिर्जमनो हंसः सुपूर्णो भुजगोत्तम हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृत्यो सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरहरिः गुरुर्गुरुत्तमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्रग्भि वाचस्पतिरुदारतिः अग्रनिर्ग्रामणि श्रीमान् न्यायो नीता समीरणः सहस्रमूर्धः विश्वात्मा सहस्राक्षः सहस्रपान् आवर्तनो निवृत्तात्मा संवृत्तः सम्प्रमर्दनः अह संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभिग्विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असंख्यो प्रमेयात्मा विशिष्ट शिष्टकृच्छिः सिद्धार्थ सिद्ध संकल्पः सिद्धिरसिद्धि साधनः वृषाहि वृषभो विष्णुर्विश्वरवा वृषोदरः वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो धरो वाग्मी महेन्द्रो वसुतो वसुः नैकरूपो यद्रूपः शिविष्टा प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः रिद्धः स्पष्टाक्षरो मन्त्रः चन्द्रांशुर्भास्कराद्युतिः अमृतांशुर्धरो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्म पराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगाधिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजीर्णन्दजित् इष्टो विशिष्टशिष्टेष्टः शिखण्डी नौशो वृषाक्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपापतिरधिष्ठानः अप्रमत्ता प्रतिष्ठितः स्कन्धः स्कन्धधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारसुरसौरीजनेश्वरः अनुकूलसदावर्तः पद्मपद्मनिवेक्षणः पद्मनाभवरविन्दाक्षः पद्मगर्भः शरीरभृत् मार्दिरिद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवांसमितिञ्जयः विक्षोहितो मार्गो हेतु दामोदरः सः महीधरो महाभागो वेगवानमिताशनः पद्मभक्षो वनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो भुवः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परन्ति परमस्पष्टः तुष्टपुष्टः शुभेक्षणः रामो विरामो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तवायुरदक्षजा ऋतुसुदर्शनः कालः परमेष्टि परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणा विस्तारस्थावरस्थानो प्रमाणं बीजमव्ययम् अर्थो महाकोशो महाभोगो महाधनः अनिर्णस्तविष्टो भूर्धर्मयुक्तो महामकः नक्षत्रनेमि नक्षत्री क्षमः श्यामः समीहनः यज्ञो मयज्ञश्च क्रतुसत्क्रं शताङ्गति सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोषः मनोहरोजितक्रोध वीरबाहुर्विदारणः स्वापनः स्वपसो व्यापी नैकात्मानेककर्म क्रियेत् सरोवत्सि रत्नगर्भोदनेश्वरः रत्नगुब्धर्मी रथसक्षरमक्षरम् अभिज्ञाता सहस्रांशो विधाता कृतलक्षणः गवस्ति नेमि सत्त्वस्थः सिंहो भूतमहेश्वर आदिदेवो महादेवो देवेशो देववृद्गुरु उत्तरभोपतिर्भोक्ता ज्ञानगम्य पुरातन शरीरभूतवृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमभृतपः सोमभृजित् पुरुषोत्तमः विनयो जय सत्यसन्धो दासारः सात्वताम्पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भोरिनिरनन्दात्मा महोदधिशयन्तकः अजो महारः स्वावाद्योजिता मित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मात्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपति त्रिपदशीर्षाध्यक्षो महासिंह कृतान्तकृत महावराहो गोविन्दो सुषेणा कनकाङ्गति गुह्यो गभीरो गहनो गुप्तचक्र गदाधर वेदासाङ्गजुता कृष्णोद्र सङ्कर्षणोच्युत वरुणवारुणो वृक्ष पुष्कराक्षो महामना भगवान् भगवानन्दी वनमाली हलायुध आदित्यो ज्योतिरादित्य सहिष्णुर्गति सत्तमा सुधन्वाखण्ड परशुर्धनो दिविस्वीक् सर्वदृग्व्यासो वाचस्पतिरयो निज त्रिसामा साम निर्वाणं वेषजं विशाख सन्न्यासकृच्छमा शान्तो निष्ठा शान्ति परायणं शुभांग शान्तिदा स्रष्टा कुमुदा कुवलेशय गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः श्रीवृतात्मा संक्षिप्ता क्षेमकृच्छिवा श्रीवत्सवक्षा श्रीवासा श्रीपति श्रीमताम्बर श्रीधा श्रीश श्रीवास श्रीधि श्रीविभावन श्रीधर श्रीकर श्रेय श्रीमालोकत्रयाश्रय स्वक्ष संगशतानन्दो नन्दिज्योतिर्गणेश्वर विजितात्मा विधेयात्मा सत्कीर्ति छिन्न संशय उदीर्णः सर्वतश्चक्षुरनिशा शाश्वतस्थिर भूषयो भूषणो भूतिर्विशोकशोकनाशन अर्चिष्मानर्चिता कुम्भो विशुद्धात्मा विशोधन अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रम कालनेमिया वीरा शौर्यशूरजनेश्वर त्रिलोकात्मा त्रिलोकेश केशवा केशिहा हरि कामदेव कामपाल कामिकान्तकृतागम अनिर्देश्य वपुर्वि
विष्णु गिरोनन्तो धनञ्जय ब्रह्मणो ब्रह्मविद्ब्रह्मा ब्रह्म ब्रह्म विवर्धन ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रिय महाक्रमो महाकर्मा महातेजा महोरग महाक्रतुर्महायज्वा महायज्ञो महाहविस्तव्यस्तव प्रिय स्तोत्रं स्तुतिस्तोतारणप्रिय पूर्णगुरवेता पुण्य पुण्यकीर्तिरनामय मनोजवस्तीर्थकरो वसुरेता वसुप्रदा वसुप्रदो वासुदेवो वसुर्वसुमना हवे सद्गति सत्कृति सत्ता सद्भूति सत्परायण सुरसेनो यदुश्रेष्ठ सन्निवासा स्वयामुन भूतावासो वासुदेव सर्वासु निलयो नला दर्पः दर्पदो दृप्तो दुर्धरोधा पराजिता विश्वमूर्तिर्महामूर्ति दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्ति सदानन एकोनैक सवका किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सल सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो घृताशीलश्चल अमानि मानदो मान्यो लोकस्वामी त्रिलोकधृक्सुमेधावेदजो धन्य सत्यमेधाधराधर तेजविशोदितिधर सर्वशस्त्रवृताम्बर प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रज चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकः समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुस्तन्तुस्तन्तवर्धन इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दरो रत्ननाभः सुलोचन अर्को वाजसनः शृङ्गे जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षभ्य सर्वभागीश्वरेश्वर महारथो महाकर्तो महाभूतो महानिधिः कुमुदा कुन्दर कुन्द पर्जन्य पावनो नील अमृतासोऽमृतवपु सर्वज्ञ सर्वतोमुख सुलभ सुकृत सिद्ध शत्रुजित् शत्रुतापन निकृतो दुम्बरो सप्तचारुणान्द्र सहस्रादि सप्तजीव सप्तेदा सप्तवाहन अमूर्तिरनभो चिन्त्यो भयकृद्भयनाशन अनुर्विहस्तस्थूलो गुणभिर्निर्गुणो महाधृता सदित शास्य प्राग्वंशो वंशवर्धन भारतगतो योगी योगिशा सर्वकामद आश्रम श्रवण क्षाम सुपर्णो वायुवाहन धनुर्धरो धनुर्वेदो दण्डो दमयितादम अपराजित सर्वसो नियन्ता नियमो यम सत्त्ववान् सात्विक सत्य सत्यधर्मापरायण अभिप्राय प्यारोह प्रियकृत्प्रतिवर्धन विहाय सगतिर्ज्योति सुरुचिर रविर्विरोचन सूर्य सविता रविलोचन अनन्तो भोक्ता सुखदो नैकजो ग्रज अनिर्विण्ण सदामर्षि लोकाधिष्ठानमद्भुत सनातनतम कपिल कपिरप्रियः स्वस्ति स्वस्ति दक्षिण अरौद्र कुण्डली चक्रे विक्रमजित साधन शब्दादिग शब्दसः शिशिर सर्वरीकर अक्रूरफेसलो दक्षो दक्षिणा शमिनाम्बरः विद्वत्तमो वीतमया पुण्यश्रवण कीर्तन उत्तारणो दुष्कृतिया पुण्यो स्वप्ननाशन वीरारक्षण सन्तो जीवनाभिवस्थित अनन्तरूपो अनन्तश्रीजितमन्युर्भयापः चतुरस्रोग विरात्मा विदिशो व्यादिशो दिशा अनादिर्भुर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जनो जनजन्मादि भीमो भीमपराक्रम आहारनिलयो धाता पुष्पहास प्रजागर ऊर्ध्वगः सत्पदाचारः प्राणदः प्रणवः प्राणं प्राणनिलय प्राणभृत् प्राणजीवन तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिग भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञविधिर्यज्वा यज्ञाङ्गो यज्ञवाहन यज्ञविधिर्यज्ञ यज्ञभोग यज्ञसाधन यज्ञान्तर्विद्यज्ञमन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखान सामगायन देवकी नन्दन स्रष्टा क्षुतिः पापनाशन शङ्खवीणनन्दकी चक्री शारदन्वागदाधर रथाङ्गपाणि रक्षोभ्य सर्वप्रहरणायुध इदं सर्वप्रहरणायुध ॐ नमः इदं कीर्तनीयस्य केशवस्य महात्मना नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं य इदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् न शुभं प्राप्नुयात् किञ्चित् स्वमुत्रेह च मानव वेदान्तगो ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धस्य शूद्रसुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी जातमाप्नुयात् कामानाप्नुयात् ग्रामे प्रजार्थी प्राप्नुयात् प्रजाम् भक्तिमान्य सदोत्थाय शुचिसद्गतमान सहस्रं वासुदेवस्य नाम्नमेतत् प्रकीर्तये यशः प्राप्नोति विपुलं प्राधान्यमेव च जलां श्रियमाप्नोति श्रेय प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोदिमान् बलरूपगुणान्वितो रोगार्थमुच्यते रोगात् बद्धमुच्येत वन्दनात् भयान्मुच्येत मेतस्तु मुच्येतापन्नापद दुर्गान्यदितरत्यासु पुरुषः पुरुषोत्तमं सुवर्णाम सहस्रेण नित्यं भक्तिसमन्वितः श्रेयो मर्त्यो वासुदेव परायण सर्वपापपरिशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानां शुभं विद्यते क्वचित् जन्ममृत्युजराव्याधि भयं नैवोपजायते मदीयानां श्रद्धा भक्तिसमन्विता युज्यतात्मसुखशान्तिः श्रीते स्मृतिकीर्तिभिः न कृतो न च मात्सर्यं न लोभो नाशुभामति भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे चन्द्रार्कनक्षत्राक्षं दिशो भूर्महो दधि वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं श्री वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजोबलं धृति वासुदेवात्मकान्याः क्षत्रं क्षत्रज्ञ
एव च सर्वागमानामाचारप्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रवृत्तदर्शयतरो देवा भूतानि धातव जङ्गमाजगमं तेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दय एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्य इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेद् चेत् पुरुषः श्रेयप्राप्तं सुखानि च विश्वेश्वरमजं देवं जगतः प्रवाप्येयं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् तत्त्वेश्वरमजं देवं जगतः प्रवाप्येयं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् ॐ तत्सदिति श्रीमहाभारते शतसाहस्र्यां संहितायां वैयासिक्याम् अनुशासनिके पर्वणि युधिष्ठिरसंवादे श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रम् ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति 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 शान्ति।